ॐ सहस्रभास्करस्फुरत्प्रभाक्षदुर्निरीक्षणं प्रभग्नक्रोरकृद्धिरम्यकश्यपोरुरस्थलम् अजस्त्रचाण्डगर्भरप्रभिन्नरौद्रगर्जनम् उदग्रनिग्रहाग्रहोग्रविग्रहाकृतिं भजे। स्वयम्भुजं भुजं भजित् प्रमुख्य दिव्यसम्भ्रमं विजृम्भ्यमद्यदुत्कटोग्रदैत्यकुम्भकुम्भिनिन् अनर्गलाटहासनिस्पृहाटदिग्गजार्भटिं युगान्तिमान्तमत्कृतां दधिकृतान्तकं भजे। जगज्ज्वलद्दहद्ग्रसद्बृहत्स्फुरन्मुखार्भटिं महद्भजद्भवद्दहद्ग्रसल्लसत्कृताकृतिम् हिरण्यकश्यपसहस्रसंहरत्समर्थकृन्मुहुर्मुहुर्मुहुर्गलध्वनन् नृसिंहरक्षमाम् जगत्त्ववक्रविक्रमक्रमक्रमक्रियाहरं स्फुरत्सहस्रविस्फुलिङ्गभास्करप्रभाग्रसत् धगद्धगद्धगज्ज्वलद्महद्भ्रमत्सुदर्शनोन्मदेवभित्स्वरूपभृद्भवत्कृपारसामृतम् विपक्षपक्षराक्षसाक्षमाक्षरूक्षवेक्षणं सदाक्षगत्कृपाकटाक्षलक्ष्मीलक्ष्मवक्षसम् विचक्षणं विलक्षणं सुदीक्षणं प्रतीक्षणं परेक्षदीक्षरक्षशिक्ष साक्षिणं क्षपं भजे। अपूर्वशौर्यधैर्यवीर्य दुर्निवार्य दुर्गमम् अकार्यकृद्धनार्यगर्भपर्वतप्रहर्यसत् प्रचार्य सर्वनिर्वहन् सुपर्यवर्यपर्विणं सुतार्यकार्यभार्यभृत्वचारवर्यनं भजे। प्रपत्तिनार्द्रनाभनाभिवन्दन प्रदक्षिणानदाननाङ्गवाङ्मनस्परज्जपस्तु भद्गता अश्रुपूरणार्द्रपूर्णभक्तिपारवश्यता सकृत्क्रियाचरद्धवत्कृपा नृसिंहरक्षमा। दरिद्रदेवि दुष्टदृष्टिदुःखदुर्भरं हरं नवग्रहोग्रवक्रदोषणादिव्याधिनिग्रहम् परोषधादिमन्त्रयन्त्रतन्त्रकृत्रिमं हनं अकालमृत्युमृत्युमृत्युमुग्रमूर्तिनं भजे। करालवक्त्रकर्कशोग्रवज्रदंष्टमुज्ज्वलं कठारखड्गकुन्दरोमराङ्कुशोन्नखायुधम् महभ्रयोदभग्नसञ्जलज्ञटाधटालकं जगत्प्रमूर्जिताटहासचक्रवर्तिनं भजे। नवग्रहापमृत्युकण्डवास्तुरोगवृश्चिकाः अग्निपारपाग्निकाननाग्निशत्रुमण्डला प्रवाहच्युद्विभासदुःख तस्करप्रयोगदुष्प्रभाजसङ्कटात् सदा नृसिंह रक्ष मां प्रभो। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं वेशनं भद्रं मृत्युमृत्युं नमाम्यहम्। वज्रनखाग विद्महे तीक्ष्णतग्गुष्ट्राक धीमहि तन्नो नारसिंह प्रचोदयात्।